श्रीगुरुभ्यो नमः। स्वागतं सर्वेभ्यः। एतावत्पर्यन्तमपि अस्माभिः अभाववादेषु त्रिषु नाम ध्वनिविरोधिवादेषु त्रिषु नाम त्रयः ध्वनिविरोधिवादाः सन्ति। तेषु प्रथमः अभाववादः। तत्र अभाववादेपि त्रयः प्रकाराः। एतत् सर्वमपि दृष्ट्वा अस्माभिः अभाववादसमर्थकश्लोकस्यापि नाम यस्मिन्नस्ति न वस्तु किञ्चन इत्यादि श्लोकस्यापि व्याख्यानं दृष्टम्। इदानीं द्वितीय ध्वनिविरोधिवादः भाक्तवादः इति उच्यते। तद्विषये किञ्चित् पश्यामः। भाक्तमाहुस्तमन्ये इति पूर्वं पठितमस्माभिः। अन्ये तं ध्वनिसंज्ञितं काव्यात्मानं गुणवृत्तिः इत्याहुः इति वृत्तौ आनन्दवर्धनेन लिखितमस्ति। भक्तिः नाम लक्षणा अभिधेयेन सारूप्यात् सामीप्यात् समवायतः वैपरीत्यात् क्रियायोगात् लक्षणा पंचधामता इति अभिनवगुप्तपादैः लक्षणायाः पंचप्रकाराः नाम लक्षणायां यत् मुख्यार्थलक्ष्यार्थयोः सम्बन्धः भवति सः सम्बन्धः पञ्चविधः भवितुमर्हति इति उक्तमस्ति। एवं पञ्चप्रकारेण उक्ता लक्षणा नाम भक्तिः उपचारविशेषात्मिका भवति। तत्र सारूप्यादिना सम्बन्धेन सारूप्यं सामीप्यम् इत्यादि ये सम्बन्धाः उक्ताः तेन सम्बन्धेन अभिधेयसम्बन्धिनः अर्थान्तरस्य बोधिका भवति लक्षणा। भज्यते सेव्यते प्रसिद्धतया उद्घोष्यते इति भक्तिः इति योगवती समारोपिता गौणीशक्तिः समारोपिता व्यापारः अयम्। अत एव मम्मटाचार्यैः अपि काव्यप्रकाशे उक्तमस्ति यत् लक्षणा आरोपिता क्रिया इति। अभिधावत् सहजा क्रिया तद्नास्ति। तस्याः आगतः नाम तज्ज्ञान प्रयोज्य आरोपीय विषयताश्रयः भाक्तः भवति। तं भाक्तम् ध्वनिसंज्ञितम् इत्यस्य ध्वन्यते इति योगेन ध्वनिनामानं काव्यात्मानं साररूपतया काव्यजीवनाधायकं व्यङ्ग्यं ये अङ्गीकुर्वन्ति। अन्ये लक्षणापक्षपातिनः भट्टोद्भटादयः आहुः इत्यर्थः। तादृशं व्यङ्ग्यं यत् काव्यजीवनाधायकम् इति आनन्दवर्धनेन प्रतिपादितं तं व्यङ्ग्यं भट्टोद्भटादयः लक्षणा भाक्तम् इति आहुः वदन्ति इत्यर्थः। एवं गुणैः इत्युक्ते पूर्वोक्तसामीप्यादिभिः साम्यप्रयोजकैः तैक्षण्यादिभिः सामीप्यादिभिः वृत्तिः शब्दस्य कल्पितशक्तिः यत्र असौ गुणवृत्तिः अर्थात् लक्ष्यार्थः इत्यर्थः। अनेन किं स्पष्टं जातम्? एतैः भाक्तवादिभिः एतदेव उच्यते यत् आनन्दवर्धनाचार्यः यं व्यङ्ग्यार्थम् इति वदन्ति सः अर्थः एतेषां मते लक्ष्यार्थः। यतोहि लक्षणाव्यापारेण भाक्तं खलु लक्षणाव्यापारेण आगतः इति हेतोः तेषां मते लक्ष्यार्थः भवति। एवं भक्तिः नाम लक्षणा गुणवृत्तिः अमुख्यवृत्तिर्वा उच्यते। तदन्तर्भूतत्वेन ध्वनेः भाक्तत्वं
प्राचां मतानुसारेण अभिधा मुख्यवृत्तिः भवति, तदतिरिक्तया यया वृत्त्या शब्दः प्रवर्तते सा शब्दस्य अमुख्यवृत्तिः इति उच्यते। अभिधाख्यया मुख्यया वृत्त्या बोधितः अर्थः मुख्यार्थः, तदनुसारेण व्यङ्ग्यार्थः अमुख्यार्थः भवति, व्यञ्जना च अमुख्या वृत्तिर्भवति। तेन च ध्वनिः अमुख्यार्थतया परिगृहीतो भवति। एतदेव ध्वनेः भाक्तत्वम् इति उच्यते। वस्तुतः गङ्गायां घोषः इत्यादिषु प्रवाहादि मुख्यार्थः बाधिते सति किं भवति, लक्षणाव्यापारेण अस्माभिः गङ्गातटः इत्यर्थः स्वीक्रियते। गङ्गातटः इति अर्थस्वीकारे कः व्यापारः प्रयुज्यते? अमुख्यः व्यापारः लक्षणा प्रयुज्यते। तेन गङ्गातटः इति अमुख्यः एव अर्थः स्वीक्रियते। पुनः यत् शीतत्वपावनत्वादीनाम् अतिशयप्रतीतिः इति यः वर्तते सः अपि अभिधया न ज्ञायते, नाम मुख्यवृत्त्या न ज्ञायते इति हेतोः शीतत्वपावनत्वादि अतिशयोऽपि अमुख्य एव इति एतेषां मतं, भाक्तवादिनां मतं। परन्तु तत्र तादृशप्रयोगे वस्तुतः सर्वप्रधानः भवति व्यङ्ग्यार्थः, सः व्यञ्जनाव्यापारेण गम्यते इत्येव अस्माभिः स्वीकरणीयं। भाक्तवादिनां मते व्यङ्ग्यार्थोऽपि लक्षणाव्यापारेणैव लक्षितः अर्थः भवति, व्यङ्ग्यार्थोऽपि। एवम् इयम् अमुख्यवृत्तिरेव शक्यसम्बन्धलक्षणात् लक्षणा, गुणद्वारेण वर्तनात् गुणवृत्तिः इति च उच्यते। केवलं तयोः व्युत्पत्तिः भिन्ना, अर्थः समान एव। प्राचीनाः आलङ्कारिकाः यद्यपि ध्वनिनाम्ना गुणवृत्त्यादीनां व्यवहारं न कुर्वन्ति, तथापि गुणवृत्त्यादिभिः ध्वनिमार्गं नूनं स्पृशन्ति ते। नाम इदानीं गङ्गायां घोषः इत्यत्रापि साक्षात् प्रवाहार्थात् शीतत्वपावनत्वादीनाम् अतिशयपर्यन्तं गन्तुं न शक्यते, मध्ये गङ्गातटः इति लक्ष्यार्थोऽपि आवश्यक एव। अतः गुणवृत्त्यादिभिः ध्वनिमार्गः स्पृश्यते। काव्यालङ्कारे भामहस्य कारिका एवमस्ति एका, शब्दात् छन्दोभिधानार्थ इतिहासाश्रयाः कथाः लोको युक्तिः कलाश्चेति मन्तव्याः काव्यहेतवः इति। अत्र विवरणटीकाकारः उद्भटः स्वव्याख्याने लिखति, शब्दानाम् अभिधान अभिधाव्यापारः मुख्यः गुणवृत्तिश्च इति। तत्रैव गुणवृत्तिरपि नाम लक्षणाव्यापारोऽपि अन्तर्भावितः। तत्र गुणवृत्तिः ध्वनिं स्पृशति। एवमेव वामनस्य काव्यालङ्कारसूत्रेऽपि सादृश्या लक्षणा वक्रोक्तिः इत्यत्र